चतुर्भुजा जगन्नाथ कंठ शोभित कौस्तुभ पद्मनाभः वेदगर्भः चंद्र सूर्यः विलोचनः जगन्नाथ लोकनाथ नीलाद्रिः सह परोहरि दीनबन्धुर्दया सिन्धु कृपालुः च नरक्षकः चक्रपाणि पद्मनाभो नरतमः जगत्तांग पालक व्यापी सर्वव्यापी सुरेश्वरः लोकराजो देवराजो चक्रभूपश भूपतिः नीलाद्रि बद्रीनाथश्च अनन्तः पुरुषोत्तमः कल्पतरुः विमला प्रीतिवर्धनः बलभद्र वासुदेवः माधव मधुसूदनः दैत्यारिः कुण्डरीकाक्षो वनमालिः बलप्रियः ब्रह्म विष्णु तुष्मी वंशो मुरारिः कृष्णकेशवः